अथ चतुर्दश सर्ग। अथ संवत्सरे पूर्णे तस्मिन् प्राप्ते तुरंगमे सरैवाश्चोत्तरे तीरे राज्ञो यज्ञोऽभ्यवर्तता। ऋष्य श्रृंगं पुरस्कृत्य कर्मचक्रुर्द्विचर्षभाः अश्वमेधे महायज्ञे राज्ञोस्य सुमहात्मनः। कर्म कुर्वन्ति विधिवत् याजका वेदपारगाः यथा विधि यथा न्यायम् परिक्रामन्ति शास्त्रतः। प्रवर्ग्यं शास्त्रतः कृत्वा तथैवोपसदं द्विजाः चक्रुश्च विधिवत् सर्वम् अधिकं कर्म शास्त्रतः। अभिपूज्य ततो हृष्टाः सर्वे चक्रुर्यथाविधि प्रातः सवनपूर्वाणि कर्माणि मुनिपुङ्गवाः। ऐन्द्रश्च विधिवद्दत्तो राजा चाभिष्टुतो नघः माध्यं दिनं च सवनम् प्रावर्तत यथाक्रमम्। सवनं चैव राज्ञोस्य सुमहात्मनः चक्रुस्ते शास्त्रतो दृष्ट्वा तथा ब्राह्मणपुङ्गवाः। चाहुतमभूत्तत्र स्खलितं वापि किञ्चन दृश्यते ब्रह्मवत् सर्वं क्षेमयुक्तं हि चक्रिरे। श्वः सुश्रान्तो वा क्षुधितो वापि दृश्यते न विद्वान् ब्राह्मणस्तत्र
शतानुचरस्तथा। ब्राह्मणा भुञ्जते नित्यम् नाथवन्तश्च भुञ्जते तापसा भुञ्जते चापि श्रमणा भुञ्जते तथा। वृद्धाश्च व्याधिताश्चैव स्त्रियो बालास्तथैव च अनिशं भुञ्जमानानां न तृप्तिरुपलभ्यते। दीयतामन्नम् वासांसि विविधानि च इति संचोदितास्तत्र तथा चक्रुरनेकशः। अन्नकूटाश्च बहवः दृश्यन्ते पर्वतोपमाः दिवसे दिवसे तत्र सिद्धस्य विधिवत्तदा। नानादेशादनुप्राप्ताः पुरुषा स्त्रीगणस्तथा अन्नपानैः सुविहिताः तस्मिन् यज्ञे महात्मनः। अन्नं हि विधिवत् साधु प्रशंसन्ति द्विजर्षभाः अहो तृप्तास्म भद्रन्ते इति शुश्राव राघवः। स्वलंकृताश्च पुरुषाः ब्राह्मणान् पर्यवेशयन् उपासते च तानन्ये सुमृष्टमणिकुण्डलाः। कर्मान्तरे तदा विप्राः हेतुवादान् बहूनपि प्राहुश्च वाग्मिनो धीराः परस्परजिगीषया। दिवसे दिवसे तत्र संस्तरे कुशला द्विजाः सर्वकर्माणि चकृस्ते य
यथा शास्त्रं प्रचोदिताः। षडंग विदत्रासीत् नाव्रतो न बहुश्रुतः सदस्यास्तस्य वै राज्ञः नावादकुशला द्विजाः। श्रये तस्मिन् षड्बैल्वाह्खादिरास्तथा तावन्तो बिल्वसहिताः पर्णिनश्च तथा परे। श्लेष्मातकमयस्त्वेकः देवदारुमयस्तथा द्वावेव विहितौ तत्र बाहुव्यस्तपरिग्रहौ। सर्वयेवैते शास्त्रज्ञैर्यज्ञकोविदैः शोभार्थं तस्य यज्ञस्य काञ्चनालङ्कृता भवन्। एकविंशतियोपास्ते एकविंशत्यरत्नयः वासोभिरेकविंशद्भिः एकैकं समलङ्कृताः। विधिवत् सर्वे शिल्पिभिः सुकृता दृढाः अष्टाश्रयः सर्व एव श्लक्ष्णरूपसमन्विताः। आच्छादितास्ते वासोभिः पुष्पैर्गन्धैश्च भूषिताः सप्तर्षयो दीप्तिमन्तः विराजन्ते यथा दिवि। इष्टकाश्च यथा न्यायम् कारिताश्च प्रमाणतः चितोऽग्निर्ब्राह्मणैस्तत्र कुशलैश्चुल्बकर्मणि। सचित्यो राजसिंहस्य संचितः कुशलैर्द्विजैः गरुडो रुक्मपक्षो वै
त्रिगुणोष्टादशात्मकः। नियुक्तास्तत्र पशवः तत्तदुद्दिश्य दैवतम् उरगाः पक्षिणश्चैव यथा शास्त्रं प्रचोदिताः। स्यामित्रे तु हयस्तत्र तथा जलचराश्च ये ऋत्विग्भिः सर्वमेवैतत् नियुक्तं शास्त्रतस्तदा। पशूनां त्रिशतं तत्र यूपेषु नियतं तदा अश्वरत्नोत्तमं तस्य राज्ञो दशरथस्य च। कौसल्या तं हयं तत्र परिचर्य समन्ततः कृपाणैर्विशशासैनम् त्रिभिः परमया मुदा। पतत्रिणा तदा सार्धम् सुस्थितेन च चेतसा अवसद्रजनीमेकां कौसल्या धर्मकाम्यया। होताध्वर्युस्तथोद्गाता हस्तेन समयोजयन् महिष्या परिवृत्या च वावातां च तथा पराम्। पतत्रिणस्तस्य वपाम् उद्धृत्य नियतेन्द्रियः ऋत्विक् परमसम्पन्नः श्रपयामास शास्त्रतः। धूमगन्धं वपायास्तु जिघ्रति स्म नराधिपः यथा कालं यथा न्यायं निर्णुदन् पापमात्मनः। हयस्य यानि चाङ्गानि तानि सर्वाणि ब्राह्मणाः अग्नौ प्रास्यन्ति विधिवत् स
समन्त्रा षोडशर्त्विजः। प्लक्षशाखासु यज्ञानाम् अन्येषां क्रियते हविः अश्वमेधस्य यज्ञस्य वैतसो भागयिष्यते। त्र्यहोऽश्वमेधः संख्यातः कल्पसूत्रेण ब्राह्मणैः। चतुष्टो मम हस्तस्य प्रथमं परिकल्पितम् उक्त्यं द्वितीयं संख्यातम् अतिरात्रं तथोत्तरम् कारितास्तत्र बहवः विहिताश्शास्त्रदर्शनात्। ज्योतिष्टो मायुषी चैवम् अतिरात्रौ विनिर्मितौ अभिजिद्विश्वजिच्चैवम् अप्तो र्यामो महाक्रतुः। प्राचीं होत्रे ददौ राजा दिशं स्वकुलवर्धनः अध्वर्यवे प्रतीचीन्तु ब्रह्मणे दक्षिणां दिशम्। उद्गात्रे च तथोदीचीम् दक्षिणैषा विनिर्मिता अश्वमेधे महायज्ञे स्वयंभुविहिते पुरा। क्रतुं समाप्यतु तदा न्यायतः पुरुषर्षभः ऋत्विग्भ्यो हि ददौ राजा तां धरां क्रतुवर्धनः। ऋत्विजस्त्वब्रुवन् सर्वे राजानं गतकल्मषम् भवानेव महीं कृत्स्नाम् एको रक्षितुमर्हति। न भूम्या कार्यमस्माकम् न हि शक्तास्म पालने रता स्वाध्याय करणे वयं नित्यं हि भूमिपा
निष्क्रयं किञ्चिदेवेह प्रयच्छतु भवानिति। मणिरत्नं सुवर्णं वा गावो यद्वा समुद्यतम् तत्प्रयच्छ नरश्रेष्ठ धरण्यान प्रयोजनम्। एवमुक्तो नरपतिः ब्राह्मणैर्वेदपारगैः गवांशतसहस्राणि दशतेभ्यो ददौ नृपः। दशकोटि सुवर्णस्य रजतस्य चतुर्गुणम् ऋत्विजश्च ततः सर्वे प्रददुस्सहिता वसु ऋस्य शृङ्गाय मुनये वसिष्ठाय च धीमते। ततस्ते न्यायतः कृत्वा प्रविभागं विजोत्तमाः सुप्रीतमनसः सर्वे प्रत्यूचुर्मुदिता भृशम्। ततः प्रसर्पकेभ्यस्तु हिरण्यं सुसमाहितः जाम्बूनदं कोटिसंख्यं ब्राह्मणेभ्यो ददौ तदा। दरिद्राय द्विजायाथ हस्ताभरणमुत्तमम् कस्मै चिद्याचमानाय ददौ राघवनन्दनः। ततः प्रीतेषु नृपतिः द्विजेषु द्विजवत्सलः प्रणाममकरोत् तेषाम् हर्षपर्याकुलेक्षणः। तस्याशिशोथ विधिवत् ब्राह्मणैः समुदीरिताः उदारस्य नृवीरस्य धरण्यां प्रणतस्य च।
प्रीतमनाराजा प्राप्य यज्ञमनुत्तमम् पापापहं स्वर्णयनम् दुष्करं पार्थिवर्षभैः ततो ब्रवीदृश्य शृङ्गम् राजा दशरथस्तदा कुलस्य वर्धनं त्वं तु कर्तुमर्हसि सुव्रता तथेति च स राजानम् उवाच द्विजसत्तमः भविष्यन्ति सुता राजन् चत्वारस्ते कुलोद्वः इत्यार्षे श्रीमद् रामायणे वाल्मीकीय आदि काव्ये बालकांडे चतुर्दश सर्गः।